श्रुति स्मृति पुराणोक्त फलप्राप्ति हेतवे मम सहकुटुम्बस्य सहपरिवारस्य क्षेम स्थैर्य आयु आरोग्य ऐश्वर्य अर्थम अभिवृद्धम आधिभौतिक आधिदैविक आध्यात्मिक त्रिविध ताप शमनार्थम हेतवे धर्म अर्थ काम मोक्ष फलप्राप्ति हेतवे इदम अहम श्री गौरी गणेश पूजनम श्री नवग्रह मंडल पूजनम श्री कलश देवता पूजनम श्री लिंगतोभद्र पूजनम श्री वास्तुमंडल पूजनम सहितम प्रधानपीठ सर्वतोभद्र मंडल पूजनम श्री मद भागवत ज्ञान यज्ञ सप्ताह महापुराण श्रवणम पूजनम इत्यादि करिष्ये। नमो ब्रह्मण्यदेवाय गोब्राह्मण्यहिताय च जगद्धिताय कृष्णाय गोविंदाय नमो नमः। प्राकृति भद्राये नियता प्रणता स्मताम। ओम अम्बे अंबिके अंबालिके नमानयति कच्चना सुस्वस्तिका सुभद्रिकां काम्पीलवासनिं हेमाद्रितनयां देवी वरदां शंकरप्रियां लंबोदरस्य जननीं गौरीमावहाम्यहं। तीन बार कहेंगे ओम गंगणपते नमः, ओम गंगणपते नमः, ओम गंगणपते नमः। ध्यानार्थे अक्षतानि पुष्पाणि समर्पयामि। महाराज कपूर दो तो उसमें से। अपहं सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं सुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। दीपनाथाय नमः। सकल पूजा पूर्वकं सकल उपचारार्थ गंधापुष्पैः संपूज्य। बोलिए दीप नारायण भगवान की जय। सुतो बुधश्च गुरुश्च शुक्र शनि राहु केतव सर्वे ग्रहा शांतिकरा भवन्तु। ओम भूर्भुवः सूर्य आदि आवाहित नवग्रह मंडल से देवताभ्यो नमः। ध्यानार्थे अक्षतानि पुष्पाणि समर्पयामि। अश्वहस्ताय दशासनाय जलाधिनाथाय नमो नमस्ते। हरि ओम मतोक्तायामि ब्रह्मणा वन्दमानस्तदा शास्ते यजमानो हविर्भिः ऐडमान वरुणया बोध्युरुष गुंसमान आयु प्रमुखी अस्मिन् कलशे वरुणं साङ्गं सपरिवारं सायुधं सशक्ति कमहवायामि। बोलिए कलश देवता की जय। ऊपर लग जाता। स्वाहा मातरो लोकमातरः धृतिः पुष्टिस्तथा तुष्टिरात्मनः कुलदेवता गणेशेनाधिकायोता वृद्धो पूज्याश्च षोडशका षोडश मातृकाभ्यो नमो नमः। ध्यानार्थे अक्षतानि पुष्पाणि समर्पयामि। भूतेषु चेतनित्याभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। जय त्वं देवी चामुण्डे जय भूतातिहारिणी जय सर्वगति देवी कालरात्रि नमोस्तुते। अम्बे माता की जय। धाराध्यक्षतानि पुष्पाणि समर्पयामि। फिर से रखेंगे अक्षत पुष्प। चारु चंद्रावतंसं रत्नाकल्पोज्ज्वलांग परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तातस्तुत मम गणैर्व्याघ्रकीर्तिं वसानं विश्वाद्यं विश्वबन्ध्यं निखिल भयहरं पंचवक्त्रं त्रिनेत्रम्। नागेन्द्रहाराय त्रिलोचनाय भसमाङ्गरागाय महेश्वराय चन्दनचर्चिताय नन्दीश्वर प्रमथनाथ महेश्वराय मन्दार पुष्प बहु पुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय। 3 बार कहेंगे ओम नमः शिवाय, ओम नमः शिवाय, ओम नमः शिवाय। ध्यानार्थ अक्षतानि पुष्पाणि समर्पयामि। श्री शंकर भगवान की जय। नमो नमस्ते। ओम भूर्भुवः स्वः भोरुणम यहाँ गच्छ यहाँ तिष्ठ स्थापयामि पूजयामि च। कलश के ऊपर निवेदित करेंगे ये साड़ी वाले। हाँ, ध्यानार्थ अक्षतानि पुष्पाणि समर्पयामि। फिर से रखेंगे। वासनम योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरणं सर्वलोकैकनाथं शशङ्खचक्रं सकरीटकुण्डदाक्षिशिरोरुबाहवे सहस्रनाम्ना पुरुषाय शाश्वते सहस्रकोधापतिं त्वां शरणं व्रजाम्यहं। मधुर मधुरमेतत् मङ्गलं मङ्गलानां सकल निगम वल्ले सतफलं चित्तस्वरूपं सकित परिगीतं श्रद्धया हीलया वा भृगुनरमात्रं तारये कृष्णनाम। कर्णवस्त्रा मता शान्तिं प्रयच्छ मे। एतावानस्य महिमातो जायाश पूरुषः पादोस्य विश्वाभूतानि विपादस्यामृतं दिवि। ओम सर्वभूताधिकाशं मे लोकलज्जा निवारणे मयो निपाद्ये तुभ्यं वस्त्रं। समर्पयामि। ॐ यज्ञोपवीतं परमं पवित्रं। यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत् सहजं पुरस्तात् आयुष्यमाग्रं प्रतिमुञ्च शूरं यज्ञोपवीतं बलमस्तु तेज यज्ञोपवीतं। हाँ, एक और ऐसे भी उनका स्नान होगा। प्रतिगृह्यतां गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यणि ईश्वरी सर्वभूतानां कामिहो भवये श्रियं। चन्दनस्य महत्त्वपूर्णं पवित्रं पापनाशकम् आपदाहर्ते नित्यं लक्ष्मी वसते सर्वदा। श्रियस्पते लक्ष्मीश्च पत्नाः बहुरात्रेः पार्श्वे नक्षत्राणि ततो विश्वं गव्यागमसाशनानसने अभि ततो विराट जायत विराजो अभिभूरुका सजातो अचरिष्यत भूमिमतो पुरः तस्मात् जज्ञात् सर्वहुतमृतं त्रिकराज्यं पशुंस्ताञ्चक्रे वायव्या नारवित्राः स्थिरैरङ्गै तुष्टुवागुंसस्तनोभिर्वशि वहिदेवहितं यदायुः शतमिन्नु शरदो वन्ति देवः यत्रानुशक्राज। माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजन अदितिर्जातमदितिर्जनित्वम् द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः। शान्तिर्वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः। चंदन का तिलक देंगे महाराज, इसी में ये उस वाले के। अच्छा ये भी पहनाइए भैया। दिव्यगंध समायुक्तं महापरिर्मलाद्भुतं गन्धर्द्रव्यमिदं भक्त्या दत्तं दुर्वाकुरं च समर्पयामि। बालकृष्णाय नमः, लक्ष्मीनारायणाभ्यां नमः। इदं फलं मया देव स्थापितं पुरतस्तव येन मे सफला वाप्तिर्न भवेत् जनमनि जनमनि। तो पीछे ठाकुर जी के पास में माता च पार्वती देवो स्वाहा ब्रह्मणे नमः। नैवेद्यान्त्युत्तरापोष्णार्थे आचमनीयं जलं समर्पयामि। उपवासार्थे ताम्बूलं पुण्यफलं समर्पयामि। तृतीया पूजा परिपूर्णार्थे द्रव्यदक्षिणां च समर्पयामि। दक्षिणा फल वगैरह को स्पर्श कर लीजिए, हाथ को लीजिए। उरुतरस्य यर्वैश्च पर्व्यां शूद्रो अजायत वनस्पतिरतद्भूतो गन्धाढ्यो गन्धोत्तमः आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपम् आग्रापयामि। नमो नमस्ते नमो नमस्ते स्फटिकप्रभाय सुश्वेतहाराय सुमङ्गलाय सुपाशहस्ताय जसासनाय जलादिनाथाय नमो नमस्ते। ओम भूर्भुवः गौरी गणेशाम्बिकाभ्यां नमः। सूर्य आदि वाहित्नोकरणसिद्धाभ्यो नमः। कलशदेवताभ्यो नमो नमः। प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। तां नतास्म परिपालय देवी विश्वम्। ओम भूर्भुवः षोडशमातृकाभ्यो नमो नमः। षडुगष्टियोगिनीभ्यो नमो नमः। प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। फिर से रखेंगे। स्तोत्राणि सर्वा गिरो यद्यत्कर्म करोमि तत्तदखिलं शम्भो तवाराधनं करचरणकृतं वा कायजं कर्मजं। नमः पंकज नेत्राय नमस्ते पंक जांघ्रये। हे नाथ, आपकी नाभि से ब्रह्मा जी का स्थान श्री कमल प्रकट हुआ है। हे नाथ, आप उन्हीं कमल की सुंदर माला अपने गले में धारण किए हुए हैं। हे नाथ, आपके नेत्र उन्हीं कमल के समान सुरीखे, नुकीले, कोमल व विशाल हैं। हे नाथ, आपके चरणों में उन्हीं कमल के चिन्ह सुशोभित हैं। हे कृष्णचंद्र, हे गोपीजन वल्लभ, हे गोविंद, हे माधव, हम आपकी शरण में आए हैं और आपको बारंबार प्रणाम करते हैं। आपकी जय हो, जय हो, जय हो। श्री वृंदावन बिहारी लाल की जय। प्रार्थना नमस्कारान् समर्पयामि। जय गणेश जय गणेश जय गणेश देवा, माता जाई पार्वती पिता महादेवा। एकदंत दयावंत चार भुजाधारी, मस्तक सिंदूर सोहे मूस की सवारी। अंधन को आँख दे तो कुड़ियन को काया, बांझन को पुत्र दे तो निर्धन को माया। जय गणेश जय गणेश जय गणेश देवा, माता जाई पार्वती पिता महादेवा। हार जड़े फूल जड़े और जड़े मेवा, लड़ुअन का भोग लगे संत करे सेवा। जीवन की लाज पार्वती पिता महादेवा, माता जागी पार्वती पिता महादेवा। ओम जय जगदीश हरे, स्वामी जय जगन्नाथ हरे। भक्त जनों के संकट, दास जनों के संकट, क्षण में दूर कर। सहारे, माता पिता तुम मेरे, शरण कहूँ मैं किसकी, स्वामी शरण कहूँ मैं किसकी, तुम भी। ओम जय जगदीश हरे, तुम पूर्ण परमात्मा, तुम अंतर्यामी, स्वामी तुम अंतर्यामी, पार ब्रह्म पर सबके प्राणपति, स्वामी सबके प्राणपति, विधि मिलऊं तुम मैं कुमति। ओम जय दुख हरता, विषय विकार मिटाओ, पाप हरो देवा, स्वामी कष्ट हरो देवा, श्रद्धा भक्ति बढ़ाओ, श्रद्धा प्रेम बढ़ाओ, संतन की सेवा। ओम जय जगदीश हरे, श्री श्याम सुंदर जी की आरती, जो कोई नर गावे, स्वामी प्रेम सहित गावे, कहत शिव। ओम जय जगदीश हरे। आरती की जय हनुमान लला की, दुष्ट दलन रघुनाथ कला की, जाके बल से गिरिवर कापे, रोग दोष जाके निकट न जापे, अंजनी पुत्र महाबलधारी, संतन के प्रभु सदा सहाय, देवी रघुनाथ पठाए, लंका जारि सिया सुध लाए, लंगस कोट समुद्र सिखाए, जात पवन सुत बार लाए, लंका जारि असुर संग मारे, सिया राम जी के काज सवारे, लाए सजीवन लखन जियाए, श्री रघुबीर हर लाए, रघुपति कीन्ही बहुत बड़ाई, तुम लक्ष्मण मूर्छित पड़े सकारे, आनि सजीवन प्राण उबारे, बैठे पताल तोरी अमगारे, अहि रावण के भुजा उखारे, बारे भुजा सुर दल मारे, दाहिनी भुजा संत जन तारे, सुर नर मुनि आरती उतारे, जय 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 हनुमान जी उतारे, सुर नर मुनि नाथ कला की, श्री राम जय राम जय जय राम, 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 दो अक्षर का प्यारा नाम, श्री राम जय राम जय जय राम, श्री राम जय राम जय जय राम, कर्पूर गौरम हृदयारविन्दे भवं भवानी सहितं नमामि, मन्दारमाला मालांकित बेकराय, दिगंबराय दिगंबराय, नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय ओम राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम हे नटगट वंशी वाले गोकुल के राजा, मेरी अखियां तरस गए अब तो आजा। श्री कृष्ण गोविंद हरे मुरारी देवा, हे नाथ नारायण वासुदेवा, हे नाथ नारायण वासुदेवा। हरि ओम जज्ञेन जज्ञमय जन्मदेवास्तानि धर्माणि प्रथमान्यासन् रमणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्ठं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यायै स्यात् सार्वभौम सार्वायुषयान्तरा पराधातपृथिव्ये समन्तपर्जन्ये श्री राधिका महारानी की जय, श्री सद्गुरुदेव भगवान की जय, जय जय श्री राधे, जय जय। राधे जय जय श्री राधे श्याम जय भव विजयिनं घोर सर्व पाप हरो हरि वासुदेव सुतं देवं कंसचाणूरमर्दनम्।